सरस्वत्यै त्रिसरस्वत्यै नमः। ओम भाग्या दियौ बस बस एकरा हाथ में दियो छुआ कर। तेल के लऽ ले, तेल साबुन टिकली सिंदूर काजल। हाँ तो वही सरस्वती नमः। लागि गेल छै मधुबनी पेंटिंग कंपटीशन वाला। मालत्यादिनि बैठो इदं पुष्पमाल्यं पूर्ववर्षं भगवती श्री सरस्वती नमः। हाँ सब हर देते कि रसीद आवे वाला अपने उनका से या तो न लियो। कलां भारत धरम देवम शुक्लां भारत शुक्लां ब्रह्म विचार सार परमामाद्यां जगद व्यापिनीं वीणा पुस्तक धारणिं मभयदां जाड्यांधकारा। कांचनम विलसैतांसतुल्याप्रभां गौरी देहसमुद्भवं जगतम्। इधर आ एक बच्चा के नाम की छियै? बताए ना, हमरा बुझल हो, 80 छियै। आशी 3 साल लिखल छै, 80 छियै। ओ 80 थोड़े छै। ओ एक नंबर। चला चर्मजलजं घण्टं सुरावादनं शूलं पाशसुदर्शने च जगतिं अस्ति महालक्ष्मीं शरणं। उधर से मत जाओ, यहीं बैठो, गुम हो जाएगा फिर। समझ में नहीं आ रहा है बात। जय व्याधि विनाशनि मोक्ष करे, जय व्याधि विनाशनि मोक्ष करे, जय वांछित दायनि सिद्धि वरे, जय वांछित दायनि सिद्धि वरे, जय सद जय पाप विनाशनि बहु फल दे, जय पाप विनाशनि बहु फल दे, जय व्याधि व्याधि विनाशनि मोक्ष करे, जय व्याधि विनाशनि मोक्ष करे, जय वांछित दायनि सिद्धि वरे, जय बाबर दे, जय पाप विनाशनि बहु फल दे, जय पाप विनाशनि बहु फल दे, जय पाप विनाशनि भगवती हरो कमल जो हन्तं मधो केतवम् अशास्त्रकपरशं गदेषु कुलसं पदमं धनुष्कुण्डिकां दण्डं शक्तिमसिं च सेवे सेरिभमार्दनेमि महालक्ष्मीं सरोज स्थितां घण्टाशूलहलानिशङ्खमुसले चक्रं धनुसायकं हस्तारभूतं महा पुरवामात्र सरस्वते मनुभजे सिंहार्जने चारणिं। सरस्वती नमः। जननमिते नूतने वै पुराणे पुण्ये पुण्य प्रभावे हरिहांत विध्वंस मीडिये गोर गो भाग भारती स्वस्तु जनः पाठात् भवेत् स्टार्ट लाभवान पक्षद्वये त्रयोदश्याम् एकविंशति संख्या अविक्षणं पठेतस्तु शुभगो लोक विस्तृतः। वयोभवाय च नमः, शंकराय च मयस्काय च नमः, शिवाय च शिवतराय च। गिरिजामते सहचरा प्राण शरीरम्।